ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच। अयुते द्वेशतान्यष्टौ लीलया युधि निर्जिताः ते निर्गता गिरिद्रोण्यां मलिनामलवाससः। क्षुत्क्षामाः शुष्कवदनाः संरोधपरिकर्षिताः ददृशुस्ते घनश्यामं पीतकौशेयवाससम्। श्रीवत्साङ्कं चतुर्बाहुं पद्मगर्भारुणेक्षणं चारुप्रसन्नवदनं स्फुरन्मकरकुण्डलम् पद्महस्तं गदाशङ्खरथाङ्गैरुपलक्षितं किरीटहारकटककटिसूत्राङ्गदाचितं भ्राजद्वरमणिग्रीवन्निवीतं वनमालया पिबन्त इव चक्षुर्भ्यां लिहन्त इव जिह्वया जिघ्रन्त इव नासाभ्यां रम्भन्त इव बाहुभिः प्रणेमुर्हतपाप्मानो मूर्धभिः पादयोर्हरेः। कृष्णसन्दर्शनाह्लादध्वस्तसंरोधनक्लमाः प्रशशंसुर्हृषीकेशं गीर्भिः प्राञ्जलयो नृपाः। राजान ऊचुः। नमस्ते देवदेवेश प्रपन्नार्तिहराव्यय प्रपन्नान् पाहि नः कृष्णनिर्विण्णान् घोरसंसृतेः। नैनन्नाथान् वसूयामो मागधं मधुसूदन अनुग्रहो यद्भवतो राज्ञां राज्यच्युतिर्विभो। राज्यैश्वर्यमदोन्नद्धो न श्रेयो विन्दते नृपः त्वन्मायामोहितो नित्या मन्यते सम्पदोचलाः। मृगतृष्णां यथा बाला मन्यन्त उदकाशयम् एवं वैकारिकीं मायामयुक्ता वस्तु चक्षते। वयं पुरा श्रीमदनष्टदृष्टयो जिगीषया स्या इतरेतरस्पृधः घ्नन्तः प्रजा स्वा अतिनिर्घृणाः प्रभो मृत्युं पुरस्त्वा विगणय्य दुर्मदाः। त एव कृष्णाद्यगभीररंहसा दुरन्तवीर्येण विचालिताश्रियः कालेन तन्वा भवतोऽनुकम्पया विनष्टदर्पाश्चरणौ स्मरामते। अथो न राज्यं मृगतृष्णिरूपितं देहेन शश्वत्पतता रुजाम्भुवा उपासितव्यं स्पृहयामहे विभो क्रियाफलं प्रेत्य च कर्णरोचनम्। तन्नः समादिशोपायं येन ते चरणाब्जयोः स्मृतिर्यथा न विरमेदपि संसरतामिह। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीशुक उवाच। संस्तूयमानो भगवान् राजभिर्मुक्तबन्धनैः तानाह करुणस्तात शरण्यश्लक्ष्णया गिरा। श्रीभगवानुवाच। अद्य प्रभृति वो भूपा मय्यात्मन्यखिलेश्वरे सुदृढा जायते भक्तिर्बाढमाशंसितं तथा दिष्ट्या व्यवसितं भूपा भवन्त ऋतभाषिणः श्रियैश्वर्यमदोन्नाहं पश्य उन्मादकं नृणां। हैहयो नहुषो वेनो रावणो नरकोपरे श्रीमदाद्भ्रंसितास्थानाद्देवदैत्यनरेश्वराः भवन्त एतद्विज्ञाय देहाद्युत्पाद्यमन्तवत् मां यजन्तोऽध्वरैर्युक्ताः प्रजाधर्मेण रक्षथा। सन्तन्वन्तः प्रजातन्तून् सुखं दुःखं भवाभवौ प्राप्तं प्राप्तं च सेवन्तो मच्चित्ता विचरिष्यथ। उदासीनाश्च देहादावात्मा रामाधृतव्रताः मय्यावेश्य मनः सम्यङ् मामन्ते ब्रह्मयास्यथ। श्रीशुक उवाच। इत्यादिश्य नृपान् कृष्णो भगवान् भुवनेश्वरः। तेषान्ययुङ्क्तपुरुषान् स्त्रियो मज्जनकर्मणि सपर्यां कारयामास सहदेवेन भारत। नरदेवोचितैर्वस्त्रैर्भूषणैः स्रग्विलेपनैः भोजयित्वा वरान्नेन सुस्नातान् समलङ्कृतान्। भोगैश्च विविधैर्युक्तांस्ताम्बूलाद्यैर्नृपोचितैः ते पूजिता मुकुन्देन राजानो मृष्टकुण्डलाः। विरेजुर्मोचिताः क्लेशात् प्रावृडन्ते यथाग्रहाः। रथान् सदश्वानारोप्य मणिकाञ्चनभूषितान् प्रीणय्य सूनृतैर्वाक्यैः स्वदेशान् प्रत्ययापयत्। त एवं मोचिताः कृच्छ्रात् कृष्णेन सुमहात्मना ययुस्तमेव ध्यायन्तः कृतानि च जगत्पतेः। जगदुः प्रकृतिभ्यस्ते महापुरुषचेष्टितम् यथान्वशासद्भगवांस्तथा चक्रुरतन्द्रिताः। जरासन्धं घातयित्वा भीमसेनेन केशवः पार्थाभ्यां संयुतः प्रायात् सहदेवेन पूजितः। गत्वा ते खाण्डवप्रस्थं शङ्खान् दध्मुर्जितारयः हर्षयन्तः स्वसुहृदो दुर्हृदाञ्चासुखावहाः। तच्छ्रुत्वा प्रीतमनस इन्द्रप्रस्थनिवासिनः मेनिरे मागधं शान्तं राजा चाप्तमनोरथः। अभिवन्द्याथ राजानं भीमार्जुनजनार्दनाः सर्वमाश्रावयाञ्चक्रुरात्मना यदनुष्ठितम्। निशम्य धर्मराजस्तत्केशवेनानुकम्पितम् आनन्दाश्रुकलां मुञ्चन् प्रेम्णा नोवाच किञ्चन। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णाद्यागमने 73तमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।